हरिः ओम्। रामं रामानुजं सीतां भरतं भरतानुजं सुग्रीवं वायुसूनुञ्च प्रणमामि पुनः पुनः। उपस्थिताः समेपि श्रोतारः आचार्याः सम्बद्धाः विद्वांसः, अद्य अहं पुनः वाक्यपदीयस्य ब्रह्मकाण्डं पाठयितुं भवतां समेषां पुरतः उपस्थितोऽस्मि। यथा भवन्तः जानन्ति यद् अद्य षड्सप्ततिः संख्या वर्तते यस्याः कारिकायाः, अथ च सप्तसप्ततिः संख्या वर्तते यस्याः, तयोः कारिकयोः यथामति यथाशक्ति व्याख्यानं कर्तव्यमस्ति। तत्र कारिका विद्यते स्वभावभेदात् नित्यत्वे ह्रस्वदीर्घप्लुतादिषु प्राकृतस्य ध्वनेः कालः शब्दस्य इत्युपचर्यते। इतः पूर्वं प्रतिपादितं यद् स्फोटः नित्यः कालभेदव्यवहारस्य प्रयोजको भवति प्राकृतो ध्वनिः। तयतः नित्यस्य स्फोटस्य प्रयोजकः प्राकृतो ध्वनिः, अतः अवश्यमेव तस्य प्राकृतध्वनेः स्वरूपं किमस्ति इति वर्णनीयमेव प्रतिपादनीयमेव इत्याशयेनैव आचार्यः भर्तृहरिः निरूपयति प्रतिपादयति प्राकृतध्वनेः स्वरूपं। कारिकायाः अन्वयः एवं भूतः वर्तते यद् शब्दस्य नित्यत्वे प्राकृतस्य ध्वनेः स्वभावभेदात् ह्रस्वदीर्घप्लुतादिषु कालः शब्दस्य इति उपचर्यते। शब्दस्य अध्याहारः भवति। तो शब्दपदेनत्र स्फोटाख्यः शब्दः गृह्यते। अतः स्फोटस्य नित्यत्वे गतदिवसे अहम् उक्तवान् एव अस्मि यद् सजातीयभेदरहितत्वात् एकः कालभेदरहितत्वात् नित्यः देशभेदरहितत्वात् व्यापकः। अतः सर्वविधगुणसम्पन्नस्य स्फोटस्य काल अनवच्छिन्नत्वे सत्यपि स्फोटः नित्यः, किन्तु तस्य प्राकृताख्यस्य ध्वनेः प्राकृताख्यः यः ध्वनिः प्राकृतनामकः यः ध्वनिः सः कीदृशी तस्य ध्वनेः स्वरूपं किं? तो प्रकृतिभूतः विद्यते प्राकृतो ध्वनिः। कस्य स्फोटस्य प्रकृतिभूतः विद्यते प्राकृतो ध्वनिः। ध्वनिः अर्थात् तत्तदस्थानेषु वायु अभिघातजन्यस्य वायोः विकारः, तत्तदस्थानेषु वायु अभिघातजन्यः अथवा वायोः विकारभूतः यः भवति सः भवति ध्वनिः। सः ध्वनिः स्वभावभेदात् तस्य ध्वनेः अयं स्वभावः यद् सः ध्वनिः कदाचित् अल्पत्वं भजति, कदाचित् महत्त्वं भजति, कदाचित् तारत्वं भजति, शीघ्रगामित्वं भजति इति। अयञ्च भेदः उच्चारणकृतः एव अयं भेदः। ध्वनिनिष्ठः अपि यः धर्मः अल्पत्वं महत्त्वं तारत्वादि रूपः यः धर्मः, सः धर्मः अपि उच्चारणकृतः एव। तस्मिन् धर्मेपि उच्चारणकृतः एव भेदः। अतः ह्रस्वदीर्घप्लुतादिषु प्लुतसंज्ञक भेदेषु भेदकारणेन
अयं कालः जातः भवति, कालः उत्पन्नः भवति। कालः इत्यत्र यथा कुक्कुटः पक्षी यदा शब्दं करोति तदा क्रमेण पूर्वं ह्रस्वम् उच्चारयति, तदनन्तरं तदपेक्षया दीर्घम् उच्चारयति, तदनन्तरं तदपेक्षया प्लुतम् उच्चारयति इति। तद्वदेव तत्र कुक्कुटरुते शब्दे कुक्कुटोच्चारितः यः शब्दः तस्मिन् शब्दे ध्वनिकृतमेव वैलक्षण्यं, ध्वनौ एव अल्पत्वं महत्त्वं दीर्घत्वं च भासते। एवं सति मात्रा एकमात्रिकः द्विमात्रिकः त्रिमात्रिकत्वादिरूपः परस्पर विलक्षणः कालः भवति। एकमात्रिकत्व द्विमात्रिकत्व त्रिमात्रिकत्व रूप परस्पर विलक्षणः भेदः कस्य भवति? कालस्य। एवं सति निर्विभागस्य एकस्य अभिन्न कालस्य स्फोटस्य संबंधी समारोप्यते उपचर्यते, समारोप्यते अभिव्यक्त अभिव्यक्त अविनाभाव संसर्गवशात् समारोप्यते, उपचर्यते अर्थात समारोप्यते। तात्पर्यम् इदमस्ति यद् ध्वनिनिष्ठः धर्मः स्फोटे शब्दे आरोप्यते उपचर्यते इति। यथा जपः पुष्पस्य स्वाभाविकः वर्णः भवति लौहित्यम्। जपा पुष्पस्य स्वाभाविकः वर्णः लौहित्यवर्णः भवति। लौहित्यवर्णस्यापि यदा शुद्धे स्फटिके जपा पुष्पस्य उपधानं भवति, जपा पुष्पे उपधानं भवति, तदा प्रतिबिंबितः सन् तत्र शुद्धे स्फटिके लौहित्यवर्णस्य समारोपः भवति। एवं सति विवेकज्ञानरहितः येषां जनानां ध्वनिस्फोटयोः मध्ये विवेकज्ञानं नास्ति, येषां जनानां जपाकुसुमशुद्धस्फटिकयोः मध्ये विवेकज्ञानं नास्ति, ते जनाः लोहितः स्फटिकः इति अभेदेन व्यवहारं कुर्वन्ति, अभेदेन व्यवहरन्ति। तद्वदेव प्राकृतः यः ध्वनिः विद्यते, प्राकृतध्वनेः यदा प्रतिबिम्बः भवति, प्राकृतध्वनेः यदा प्रभावः शुद्धे स्फोटे भवति, तदा शुद्धोपि स्फोटः प्राकृतध्वनिवत् भासते। तो शुद्धः स्फोटः यदा प्राकृतध्वनिवत् भासते, तदा अविवेकिभिः प्राकृतध्वनेः कृते एव स्फोटत्वेन व्यवह्रियते, स्फोटत्वेन व्यवहारः क्रियते इति। येषाम् अयं विवेकः नास्ति यद् प्राकृतध्वनि भिन्नः अथ च स्फोटः भिन्नः इति। एवं सति प्राकृतः यः ध्वनिः अल्पत्व महत्वादि कृतः ह्रस्वदीर्घादि वर्णेषु यः एकमात्रिकत्व द्विमात्रिकत्वादिक कालभेदः, सः ध्वनिः शुद्धे स्फोटे समारोपितः यदा भवति, तदा अभेदेन गृह्यमाणः सः उपलम्भमान नियमात्, अभेदेन गृह्यमाणः
सहोपलम्भ नियमात् ययोः अभेदः भवति तयोः समानकाले एव उपलब्धिः भवति। ययोः अभेदः तयोः समानकाले एव उपलब्धिः भवति इति कृत्वा ध्वनिस्फोटयोः समानकाले एव उपलम्भात् अविवेकिभिः स्फोटस्य यः कालः सः कालः एव न कालः ध्वनेः यः कालः प्राकृतध्वनेः यः कालः तस्यैव कालस्य कृते या तस्यैव कालस्य आरोपः क्रियते स्फोटे इति। अनन्तरं शास्त्रीय प्रक्रिया विषयः ह्रस्व दीर्घादि काल भेद व्यवहारः युज्यते एव। अतएव तपरस्तत्कालस्य इत्यस्मिन् सूत्रे भगवता भाष्यकारेण उक्तं यद् अतोभिस् ऐस् इत्यादौ ह्रस्वे तपरकरणेन रमाभिः इत्यादौ लक्ष्ये दीर्घादेः व्यावृत्तिर्लभ्यते इति। अयञ्च शास्त्रीय प्रक्रिया निर्वाहकः एव। अयञ्च आरोपः किमर्थं भवति, केन कारणेन अयम् आरोपः, तत्र आरोपस्य कारणं मात्र शास्त्रीय प्रक्रिया निर्वाहकत्वमेव। शास्त्रीय प्रक्रिया निर्वाहाय एव आरोपः तत्र भवति। अस्याः कारिकायाः इदमेव मात्र तात्पर्यम्। अग्रिमा कारिका विद्यते वर्णस्य ग्रहणे हेतुः प्राकृतो ध्वनिरुच्यते वृत्तिभेदे निमित्तत्वं वैकृतः प्रतिपद्यते। इतः पूर्वं भवद्भिः सर्वैः श्रुतमपि यद् स्फोटव्यञ्जकः भवति प्राकृतो ध्वनिः। स्फोटव्यञ्जकः भवति व्याकरणनये प्राकृतो ध्वनिः। किन्तु प्राकृतध्वनिनिष्ठः यः प्रचय अपचयकृतः कालभेदः व्यङ्गे स्फोटे शब्दे समारोप्यते। किन्तु वैकृतध्वनेः स्थितकालवृत्तिभेदस्य शब्दे वैकृतिध्वनिनिष्ठः यः धर्मः वैकृतध्वनेः यः स्वभावः यद् व्यङ्ग्यस्य स्फोटस्य चिरकालं यावत् स्थायित्वं करोति। तो अतः वैकृतध्वनेः कार्यमस्ति व्यङ्ग्यस्य स्फोटस्य चिरकालं यावत् तस्य स्थायित्वं करोति इति। तत्र शब्दे समारोपः न भवति। एवं सति प्राकृतध्वनिनिष्ठः धर्मः स्फोटे समारोप्यते। वैकृतध्वनिनिष्ठस्य धर्मस्य आरोपः न भवति स्फोटे व्यङ्गे शब्दे। तत्र कारणं किमस्ति इति कारणमिदानीं प्रतिपादयति। वर्णस्य ग्रहणे हेतुः प्राकृतो ध्वनिरुच्यते वृत्तिभेदे निमित्तत्वं वैकृतः प्रतिपद्यते। प्राकृतः ध्वनिः वर्णस्य ग्रहणे हेतुः। प्राकृतः ध्वनिः वर्णस्य ग्रहणस्य हेतुरित्युच्यते। वैकृतः वृत्तिभेदे निमित्तत्वं प्रतिपद्यते इति पद्यस्य अन्वयः प्राकृतः। प्राकृतः इत्यस्य किं तात्पर्यं? प्राकृतो ध्वनिः स्फोटव्यञ्जकः। अतः स्फोटस्य प्रकृतिभूतः ध्वनिः यतः विद्यते अतः प्राकृतिनामकः ध्वनिरिति कथ्यते। प्रकृतो भवः प्राकृतः। यत् स्फोटस्य प्रकृतिभूतः, स्फोटस्य व्यङ्ग्यस्य स्फोटस्य प्रकृतिभूतः अर्थात कारणभूतः ध्वनिः विद्यते। यह ध्वनिः विद्यते स ध्वनिरेव
प्राकृतो ध्वनिरिति। स्फोटे, स्फोट अर्थात स्फोटे इत्यस्य तात्पर्यं वर्णपदादिक्रम रूपः यः भवति सः स्फोटः। नानालक्षणानि नाना विशेषणेन महिमा मंडिताः भवति। स्फोट महिमा मंडितः भवति स्फोटः। अतः भिन्न भिन्न स्थले भिन्नं भिन्नं विशेषणं प्रदीयते। तो स्फोटे अर्थात क्रम रूपस्य ग्रहणे ज्ञाने अर्थात ज्ञाने हेतुः। कः हेतुः अर्थात प्रयोजकः। हेतुः प्रयोजकः न तु हेतुः उत्पादकः। अत्र हि प्राकृतो ध्वनिः हेतुरस्ति अर्थात प्रयोजकः अस्ति। कस्य? वर्णपदादिक्रमरूपस्य ज्ञाने हेतुः प्रयोजकः भवति प्राकृतो ध्वनिः। वैकृतः यः ध्वनिः सः ध्वनिः किं कार्यं करोति? तो प्राकृत ध्वनेः उत्तरकालभावी प्राकृतस्य संतान रूप विकारत्वात् वैकृत नामको ध्वनिः किं करोति? तो वैकृत नामको ध्वनिः वृत्तिभेदे निमित्तत्वं प्रतिपद्यते। वृत्तिभेदेन अर्थ प्राकृतेन अभिव्यक्तस्य स्फोटस्य प्राकृतेन अभिव्यक्तः यः स्फोटः तस्य स्फोटस्य वर्णादिरूपस्य अविच्छेदेन चिराचिरकाल स्थितिरूपे द्रुत मध्य विलंबिताख्य वृत्तिविशेषे निमित्त कारणत्वं प्रतिपद्यते। अर्थात स्फोट स्वरूप बहिर्भावेन ताटस्थेन तस्य चिराचर स्थितिं भजते अधचा द्रुतादि वृत्तीनां स्फोट रूपतायाः अनभ्युपगमात्। तात्पर्यम् इदमस्ति। अस्य पद्यस्य इदं तात्पर्यं विद्यते यद् ध्वनिः द्विविधा। एकः प्राकृतो ध्वनिः अपरश्च वैकृतो ध्वनिः। तत्र प्राकृतः ध्वनेः किं लक्षणं? तो प्रक्रियते स्वस्वरूपतां प्राप्यते अनया सा प्रकृतिः। यतो हि प्रकृतेः भिन्न भिन्न दर्शने प्रकृतेः भिन्नं भिन्नं लक्षणं वर्तते। अत्र यः प्रकृतः आगतः प्राकृतः, तो प्राकृतः इत्यस्य इदं तात्पर्यं प्रक्रियते स्वस्वरूपतां प्राप्यते अनया सा प्रकृतिः। प्रकृतेः भवतीति प्राकृतः स्वेन रूपेण उपरंजकतया स्फोट प्रकृतिं गतः। स्वेन रूपेण निरूपणीयतया स्फोटोपलब्धौ कारणं भवति यः सः प्राकृतो ध्वनिः भवति। प्रक्रियते स्वस्वरूपतां प्राप्यते अनया सा प्रकृतिः। प्रकृते भवतीति प्राकृतः। अर्थात प्राकृतो नामकः यः ध्वनिः सः ध्वनिरेव स्फोटम् अभिव्यनक्ति। यतः स्वयं रूपेण निरूपणीयतया स्फोटोपलब्धौ कारणं भवति, अतः सः प्राकृतः। अर्थात तस्य प्रकृतिभूतः कस्य? स्फोटस्य प्रकृतिभूतः, व्यङ्ग्यस्य स्फोटस्य प्रकृतिभूतः भवति
अतः अतएव तदनाम प्राकृतः इति। अपि च द्वितीया व्युत्पत्तिरपि वर्तते प्राकृतः इत्यस्य, यद् प्रकृतिः स्फोटाभिव्यक्तेः काले स्थानकारणाभिघातजन्यः वर्णस्वभावः प्रकृतिरेव प्राकृतः अर्थात स्वार्थे अणप्रत्ययः। स चासौ ध्वनिः प्राकृतो ध्वनिः। अर्थात स्फोटस्य वर्णरूपता प्राप्तेः मूल कारणम। स्फोटस्य वर्णरूपता प्राप्तेः मूल कारणम यह भवति सः प्राकृतो ध्वनिः। यथा अस्माभिर्ज्ञायते एव यद् स्फोटः नित्यः शुद्धः निर्विकारः भेदरहितः स्वगत अवयवरहितत्वात् एकः विकाररहितः वर्तते। किन्तु सः स्फोटः वर्णरूपतां कथं धारयति? तत्र स्फोटस्य वर्णरूपता धारणे मूल कारणमस्ति प्राकृतो ध्वनिरिति। प्राकृत ध्वनिमन्तरेण प्राकृत ध्वनि विना स्फोटस्य वर्णरूपतायाः उपलब्धिः न भवति। अतः प्राकृत ध्वनिरेव वर्णरूपतायाः उपलब्धि साधनम अर्थात उपलब्धेः मूल कारणम। यदि प्राकृतो ध्वनिः न स्यात् तदा स्फोटस्य वर्णरूपतया उपलब्धि न स्यात्। अतः स्फोटस्य वर्णरूपता उपलब्धेः मूल कारणं यद् भवति सः एव वस्तुतः प्राकृतो ध्वनिः। वैकृतो ध्वनिः द्वितीयः क्रम प्राप्तः द्वितीयः ध्वनिः विद्यते वैकृतो ध्वनिः। वैकृत ध्वनेः इदं कार्यं भवति यद् प्राकृत ध्वनिनाभिव्यक्तः यः स्फोटः विद्यते। अत्र स्फोटपदेन वायुः या अथवा आंतरः यः शब्दः सः वर्णरूपतां प्राप्तवान् इति। तो प्राकृत ध्वनिव्यङ्ग्यः यः स्फोटः तस्य स्फोटस्य प्राकृत ध्वनि उत्तरकालिकः प्राकृत ध्वनि उत्तरकालिकः व्यङ्ग्यः यः स्फोटः सः स्फोटः तस्य स्फोटस्य वर्णरूपता आधाने न हेतुः भवति वैकृतः। किन्तु प्राकृत ध्वनिनाभिव्यक्त्यस्य तस्य उपलब्धि कालस्य न्यूनाधिक तारतम्येन स्थित रूप वृत्ति भेदे। वृत्तिपदेनत्र द्रुत मध्यमा विलंबिता वृत्तिरिति। तो वृत्ति भेदे निमित्त मात्रं भवति। कः वैकृतः ध्वनिः। स्फोट स्वरूप भेदे वैकृत ध्वनेः कश्चन व्यापारः न भवति। स्फोट स्वरूपोपलब्धे मात्र प्राकृत ध्वनेरेव व्यापारः भवति। किन्तु उपलब्धस्य स्फोटस्य चिरकालस्थायित्वम् अथ च द्रुत मध्यमा विलंबितादिवृत्ति भेद कारणीभूतः ध्वनिः भवति वैकृतः ध्वनिरिति। अथवा
इदमपि वक्तुं शक्नुमः यद् उपचित अपचित प्राकृत ध्वनिभिः कालभेद भिन्नैः ह्रस्व दीर्घादि वर्णैः भेदवान एव स्फोटः अभिव्यज्यते। प्राकृत ध्वनिः कथं भूतस्य स्फोटस्य व्यंजनं करोति या प्राकृत ध्वनेः कथं भूतः स्फोटः अभिव्यज्यते यदि विचार्यते तदा केनचिदाचार्येण उच्यते अत्र यद उपचित अपचित कालभेद भिन्नः ह्रस्व दीर्घादि वर्ण भेदवान एव स्फोटः अभिव्यज्यते प्राकृतो ध्वनिभिः। अतएव न जातु ह्रस्व दीर्घादि वर्णानां व्यक्ति एकत्व प्रत्यभिज्ञा अथ च वर्णाभिव्यक्त्यंतर कालिके वैकृतस्तु स्फोटस्य उपलब्धि काल भेदेपि न स्फोटस्वरूप भेदः न स्फोटस्वरूपस्य भेदः भवतीति। यथा त्वरा आलस्यादिकृत एव द्रुतः विलंबितः उच्चारण रूप वृत्ति भेदः अयंच भेदः द्रुत मध्यम विलंबितः अयंच भेदः उच्चारण कृतः एव वर्तते। तमेव ह्रस्व वर्णमयं बालः द्रुतमुच्चारितवान् अन्यश्च विलंबितमिति ह्रस्वादि वर्ण व्यक्तेः एकत्व प्रत्यभिज्ञा दर्शनात्। एवं सति अतएव भगवान् भाष्यकारः कथयति तपरस्तत्कालस्य इत्यस्मिन् सूत्रे यद् स्फोटः तावान् एव ध्वनिकृता बुद्धिः इति। स्फोटः शब्दः ध्वनिः शब्दगुणः। स्फोटः मुख्यः सिद्धान्तः अयं वैयाकरणानां। स्फोटः शब्दः ध्वनिः शब्दगुणः। अर्थात् शब्दः अस्ति अस्मन् मते शब्दः अस्ति स्फोटः किन्तु तस्य शब्दस्य गुणः अस्ति ध्वनिः। अतः स्फोटस्य गुणः विद्यते ध्वनिः न तु ध्वनिः स्फोटः। एवं सति अन्येषु दर्शनेषु ध्वनेः कृते यः स्फोटत्व व्यवहारः कृतः वर्तते शब्दत्व व्यवहार ध्वनेः कृते एव शब्दत्व व्यवहारः कृतः वर्तते वस्तुतः सः सिद्धान्तः समीचीनः न प्रतिभाति। इदमेव खण्डयति आचार्यः। तपरस्तत्कालस्य इत्यस्मिन् सूत्रे यद् भगवता भाष्यकारेण उक्तं यद् स्फोटः शब्दः ध्वनिः शब्दगुणः इति। एतेन कथनस्य किं तात्पर्यम्? एतत् कथनस्य इदमेव तात्पर्यं यद् यैः आचार्यैः ध्वनिकृते एव शब्दत्व व्यवहारः स्वीकृतः तेषाम् आचार्याणां मतं न समीचीनं प्रतिभाति, तेषां दार्शनिकानां मतं न समीचीनं प्रतिभाति। किन्तु ध्वनिः शब्दः नास्ति, ध्वनिः शब्दनिष्ठः गुणः वर्तते, ध्वनिः शब्दस्य गुणः वर्तते न तु ध्वनिः शब्दः। अतः यैः दार्शनिकैः शब्दत्वेन ध्वनिमेव स्वीकुर्वन् यैः दार्शनिकैः शब्दत्वेन ध्वनिरेव स्वीक्रियते तेषां मतम् अस्मन्मतरीत्या न समीचीनं प्रतिभाति इति। तपरसूत्रभाष्य उद्योते इदं पद्यं हरिपद्यम् एतद् पद्य विषयेपि विचारः वर्तते यद् संग्रहकारस्य इदं पद्यं वर्तते अथवा भर्तृहरेः इदं पद्यं वर्तते। तत्र केचन आचार्याः वर्णस्य ग्रहणे हेतुः प्राकृतो ध्वनिरिष्यते इति प्राकृतो ध्वनिरुच्यते इदं पद्यं संग्रहकारस्य इति कथयन्ति। किन्तु केचन आचार्याः इदं पद्यं
आचार्य भर्तृहरेरेव विद्यते एवमपि कथयन्ति भवतु पद्य इदं पद्यं भर्तृहरेः स्यात् भाष्य संग्रहकारस्य वा स्यात् किन्तु प्रसंगः विद्यते यद् स्फोटस्य व्यङ्ग्यः स्फोटस्य व्यञ्जकः ध्वनिः भवति प्राकृतः अतः तस्य स्वरूपं कथनीयं तस्य स्वरूपं वर्णनीयम् एवमेव केन कारणेन अभिव्यक्त्यस्य स्फोटस्य चिरकालस्थायित्वं भवति सः भवति वैकृतो ध्वनिः तस्य स्वरूपस्यापि विवेचनं कर्तव्यं विवेचनीयं भवति तस्य स्वरूपम् अतः अस्मिन् पद्ये प्राकृतध्वनेः स्वरूपं वैकृतध्वनेः स्वरूपमिति वर्णितमस्ति एवं रीत्या प्रतिभाति यद् इदं पद्यं यतः क्रमप्राप्तविषयस्य प्रतिपादनं करोति अतः पद्यमिदं भर्तृहरेरेव अथ च अस्मिन् पद्ये यत् किमपि प्रतिपादितं भवति तत् सर्वं तपरसूत्रे भाष्ये अपि प्रतिपादितमस्ति अतः मन्ये तपरसूत्रं भाष्यं मनसि निधाय आचार्येण भर्तृहरिणा इदं पद्यं निर्मितं स्वसिद्धान्त प्रतिपादनाय अस्याः कारिकायाः इदमेव तात्पर्यम् अधिकं व्याख्यानं नास्ति अद्य कारिका यतः कारिकाद्वयस्य व्याख्यानं जातम् अतः अहम् अद्यैव विरमामि पुनः भगवदेच्छया उपस्थितो भविष्यामि नमो नमः धन्यवादाः अस्य फेसबुक गणस्य ये श्रोतारः आचार्याः अथ च ये च संयुक्ताः इदानीं सन्तः मां शृण्वन्ति तेषां समेषाम् आचार्याणाम् अहम् एकतन्त्रेण कार्तज्ञं बिभर्मि धन्यवादान् वितरामि नमो नमः धन्यवादाः।